गंगाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां चित्तलक्ष्मी गोदावर्याः दक्षिणे तीरे काव्यवाहनजिगे बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमानव्यवहारिकचान्द्रमानेन प्रभवादिसृष्टिसंवत्सराणां नमावो मृतमाप सम्राडापो विराडापस्वराडापच्छन्दापस्यापो ज्योतिगस्यापो यजोगस्येः बृहस्पतिप्रददास्तानो भुजं च गुंहासः स्नानं समर्पयामि ॐ अहं रुद्रे रमायै नमः श्रीरङ्गं पूजयामि लोकमात्रे नमः श्रीरङ्गं पूजयामि विश्वजनन्यै नमः चतुर्थगन्धं पूजयामि वरलक्ष्मी नमः पञ्चगन्धिं पूजयामि श्रीराब्धितनयायै नमः अष्टमगन्धिं पूजयामि विश्वदाक्षिण्यै नमः सप्तगन्धिं पूजयामि चन्द्रमहोदर्यै नमः अष्टमगन्धिं पूजयामि वरलक्ष्मी नमः नवगन्धिं पूजयामि देवतायै नमः अक्षतां समर्पयामि పదమున జనించి గంగావతారము ఎత్తితివి భాగీరథుడు నిను కొలువా భూలోకానికి వచ్చితివి ఆశుతోషిని మెప్పించి అర్ధ శరీర